द्वादश सर्गः मारुत्युद्वेगः। स तस्य मध्ये भवनस्य मारुतिः लतागृहान् चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनाम्। स चिन्तयामास ततो महाकविः प्रियामपश्यन् रघुनन्दनस्य तां ध्रुवं न सीता ध्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली। स राक्षसानां प्रवरेण जानकी स्वशील संरक्षक तत्परा सती अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्य पते परे स्थिता। विरूपरूपा विकृता विवर्चसो महानना दीर्घ विरूपा दर्शना समीक्ष सा राक्षस राजयोषितो भयाद् विनष्टा जनकेश्वरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरम् न मे अस्ति सुग्रीव समीपगा गतिः सुतीक्ष्णतण्डो बलवांश्च वानरः। दृष्टमन्तपुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते साद्विवृता जातो मम श्रमः। किं नु मां वानरा सर्वे गतं वक्ष्यन्ति संगताः गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः। अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने। किं वा वक्षति वृद्धश्च जाम्बवान् अङ्गतश्च सः गतं पारं समुद्रस्य वानराश्च समागताः। अनिर्वेद श्रियो मूलम् अनिर्वेद परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। करोति सबलं जन्तोः कर्म यत्तत् करोति सः तस्मादनिर्वेदकरम् यत्नं चेष्टाहम् उत्तमम् इति संचिन्त्य भूयोऽपि विचेतुमुपचक्रमे भूयस्तावद्विचेष्यामि न यत्र विचयः कृतः। आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च निष्कुटान्तररत्याश्च विमानानि च सर्वशः। भूमिगृहांश्चैत्यगृहान् गृहाति गृहकानपि उत्पतन् निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः अपावृण्वंश्च द्वाराणि कपाटान्यवघाटयन् प्रविशन् निष्पतंश्चापि प्रपतन् उत्पतन्नपि सर्वम् अप्यवकाशं स विचचार महाकविः। चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते रावणान्तःपुरे तस्मिन् यं कपिर्न जगाम सः। प्राकारान्तररत्याश्च वेदिकाश्चैत्यसंश्रया दीर्घिकाः पुष्करिण्यश्च सर्वं तेनावलोकितम्। राक्षस्य विविधाकारा विरूपा विकृतास्तदा दृष्टा हनुमता तत्र न तु सा जनकात्मजा। रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी। नागकन्यावरारोहा पूर्णचन्द्रनिबाणनाः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा। प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाद्भृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी। सोऽपश्यंस्तां महाबाहुः पश्यंश्चान्यावरस्त्रियः विषसाद मुहुर्धीमान् हनुमान् मारुतात्मजः। उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं द्वीक्ष्यानिलसुतश्चिन्तां पुनरुपागमत्। अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामात शोकोपहतचेतनः। श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः।